ओम श्री दुर्गा सप्तशती दशमोऽध्यायः। ध्यानम्। ओम उत्तप्त हेम रुचिरां रविचंद्रवहनी नेत्रां धनुष शरयुतांग पुष्पाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ओम ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबले पादुष्टे त्वं मादुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। देवी उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यौ ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैवासीत्तदाम्बिका। देवी उवाच अहं विभूत्या बहुभिः रिहरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजो स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानां सुराणां च दारुणं शरवर्षैः शितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धं भूद्भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्र स्ततप्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रः हुङ्कारोच्चारणादिभिः। ततः शरशतैर्देवी माच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथाददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यद्धावत्तदा देवीं दैत्यानामधिपेश्वरः तस्या पतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् हताश्वः स तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरङ्घोरमम्बिकानिधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य धामयामास चिक्षेप धरणीतले स क्षिप्तो धरणी प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत् दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गतासुः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः उत्पातमेघाः शोल्का ये प्रागा संस्ते शमं सरितो मार्गवाहिन्यस्तथा सन्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तथैवान्ये नन्दृत्तुश्चापसरोगणाः बभुः पुण्यास्तथा वाताः सुप्रभो बुद्धिवाकरः जज्ज्वलुश्चाग्नयः शान्ताः शान्ता दिग्जनितस्वनाः। ॐ
इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भवधो नाम 10मोऽध्यायः। ओम।